शिक्षकः नमस्ते। नमस्ते, वदतु। गीताजयन्तीप्रयुक्तम् एका स्पर्धा अस्ति। अहं तस्मिन् मध्ये पञ्जीकरणं कृतवान्, पठितुम् आरब्धवान्। केचन संशयाः सन्ति। ओ, उत्तमम्। एवमेव स्पर्धायां भागं स्वीकरोतु। किं संशयमस्ति? पृच्छतु। महाभारतस्य कस्मिन् पर्वे भगवद्गीता अस्ति? भीष्मपर्वे। भगवद्गीता कस्यां शैल्यां लिखितम् अस्ति? अनुष्टुप् छन्दः। अर्जुनं विहाय अन्ये के भगवद्गीता श्रुतवन्तः? अर्जुनं विहाय सञ्जयः, धृतराष्ट्रः च श्रुतवन्तौ। भगवद्गीतायां कति श्लोकाः सन्ति? भगवद्गीतायां 700 श्लोकाः सन्ति। भगवद्गीता कुत्र उक्तम्? अपि च तस्याः अपरा नाम किम्? भगवद्गीता कुरुक्षेत्रे उक्तम्। तस्याः अपरनाम गीतोपनिषत्। गीतायां कति अध्यायाः सन्ति? गीतायां 18 अध्यायाः सन्ति। भवान् महाभारते 18 संख्यायाः महत्त्वं जानाति किम्? संख्यायाः महत्त्वं वा? न। शृणोतु। महाभारते 18 पर्वाणि सन्ति। महाभारतयुद्धम् 18 दिनानि प्राचलत्। सैन्ये 18 विभागाः, 18 अक्षौहिणी च आसन्। एवं वा? अहं न ज्ञातवान्। एतं विषयं बहु उपयोगकारम् अस्ति। धन्यवादः। शुभं भवतु।